नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। क्षम्यतां निमेषद्वयं विलम्बः जातः। गतसप्ताहे वयं दिनद्वयं नमस्ते भगिनी, भवत्याः वीडियो इदानीं गतम्। एवं वा? परन्तु अत्र मम स्टाप् शेर् एव दृश्यते खलु। एतत् स्लैड्स् न दृश्यते वा? स्लैड्स् दृश्यते किन्तु भवत्याः वदनं न दृश्यते भगिनी। कुत्र अस्ति? इदानीं सम्यक् अभवत्, धन्यवादः। स्लैड्स् दृश्यते खलु? आं भगिनी, स्लैड्स् अपि अस्ति, वीडियो अपि अस्ति। उत्तमम्। एतद् न गच्छति। वयं गतसप्ताहे एवं सर्वे शृण्वन्तः सन्ति इति भावयामि। 8 श्लोकाः अस्माभिः पठिताः। प्रथमदिने 4, द्वितीयदिने 4 चेति 8 श्लोकाः तत्र पठिताः। अद्य वयम् अग्रे गच्छामः। यदि प्रश्नाः सन्ति कक्षायाः अन्ते वयं प्रष्टुं शक्नुमः। पूर्वं पठिताः श्लोकाः पुनः अद्य न उच्यन्ते। कदाचित् अन्ते सर्वान् श्लोकान् समाप्य वयं पुनस्मारणरूपेण रिविजन् रूपेण तत् पुनरपि पठितुम् अस्माकं समयः अस्ति, अवसरः अस्ति। अतः इदानीं नूतनश्लोकं प्रति गच्छामः। 9मः श्लोकः अस्ति। सामान्यतः अत्र सुभाषितानि अपि भवन्ति, चाणक्यस्य नीतिः भवति अथवा मनुस्मृतेः ततः उद्धृतं भवति। एवं बहु दिग्भ्यः स्वीकृत्य एकत्रीकृताः एते श्लोकाः सन्ति। नीतिचन्द्रिका इति 9मः श्लोकः अस्ति। अपमानं पुरस्कृत्य मानं कृत्वा तु पृष्ठतः स्वकार्यमुद्धरेत् प्राज्ञः कार्यध्वंसो हि मूर्खताम्। बहु सुन्दरः श्लोकः। अपमानं पुरस्कृत्य मानं कृत्वा तु पृष्ठतः स्वकार्यम् उद्धरेत् प्राज्ञः कार्यध्वंसः कार्यध्वंसो हि मूर्खता कार्यध्वंसः हि मूर्खता। पुनरपि पदविभागः। अपमानं पुरस्कृत्य मानं कृत्वा तु पृष्ठतः स्वकार्यम् उद्धरेत्। अत्र स्वकार्यम् उद्धरेत् इति एवं पदविभागः। स्वकार्यम् उद्धरेत् प्राज्ञः कार्यध्वंसः हि मूर्खता। प्राज्ञः धीमान् बुद्धिमान् किं कुर्यात्, तेन किं करणीयम्, किं न कृतं चेत् मूर्खता भवति, सः मूर्खः भवति इति अस्मिन् श्लोके निरूपितमस्ति। पदविभागं पुनरपि पठामः। अपमानं पुरस्कृत्य मानं कृत्वा तु पृष्ठतः स्वकार्यम् उद्धरेत् प्राज्ञः कार्यध्वंसः। एतदेकमेव पदं केवलं ज्ञानार्थम् अत्र विभागः कृतः। कार्यध्वंसः हि मूर्खता। अन्वयः अस्ति। प्राज्ञः अपमानं पुरस्कृत्य मानं तु पृष्ठतः कृत्वा स्वकार्यम् उद्धरेत् इति एकं वाक्यं। कार्यध्वंसः हि मूर्खता भवति इति तात्पर्यम्। प्राज्ञः प्रकर्षेण जानाति, सः प्राज्ञः अत्यन्तं सम्यक् जानाति सः, अतः बुद्धिमान् धीमान् मतिमान् इति वक्तुं शक्यते। प्राज्ञः इत्यस्य पर्यायपदम्। बुद्धिमान् किं कुर्यात्, तेन किं करणीयम्। कदाचित् तस्य अपमाननम् अभवत् इति चिन्तयन्तु। कोऽपि तस्य समाजे बहवः अपमाननं कुर्वन्ति, गौरवमपि कुर्वन्ति, स्वागतमपि कुर्वन्ति। एवं तस्य अपमानम् अभवत्। तदा तेन किं करणीयम्। अपमानं पुरस्कृत्य अपमानं जातं चेदपि दुःखम् अकृत्वा मम अपमानम् अभवत् किल, किं करोमि इति रोदनं
न करणीयं, चिन्ता न करणीयं, तत् कृत्वा अस्तु मम मानं कृत्वा तु पृष्ठतः, मानं पृष्ठतः कृत्वा अस्तु किं वयं वदामः प्रेस्टीज् प्रश्नः इति, मम गौरवस्य प्रश्नः, अपमाननम् अभवत्, किं करणीयम् इति सः चिन्तां कुर्वन् कुर्वन् प्रकृतं यद् कार्यमस्ति तदेव न करोति चेत् सः मूर्खः भवति। अतः तदा मानं पृष्ठतः कृत्वा अस्तु यदस्ति तद् इदानीं पार्श्वे स्थापयित्वा स्वकार्यम् उद्धरेत्। सम्प्रति इदानीं यत् कार्यं करणीयं तत् सः कुर्यात्, उद्धरेत् इत्युक्ते कुर्यात्, करणीयं तेन। यदि न करोति तदा किं भवति, कार्यध्वंसः भवति। तस्मिन् क्षणे किमपि कार्यं करणीयम् अस्ति अवश्यं, स मम अपमाननम् अभवत् इति चिन्तयन् चिन्तां कुर्वन् यदि न करोति तस्यैव हानिः, कार्यध्वंसः हि मूर्खता। कार्यध्वंसः इत्युक्ते कार्यनाशः, तद् मूर्खतायै भवति। यद्यपि सः प्राज्ञः बुद्धिमान्, यदि सः न करोति तर्हि किं भवति, तदा कार्यनाशः भवति। कार्यनाशः भवति चेत् तस्य मूर्खत्वं भवति इति तात्पर्यम्। अपमानं पुरस्कृत्य मानं कृत्वा तु पृष्ठतः स्वकार्यम् उद्धरेत् प्राज्ञः, कार्यध्वंसो हि मूर्खता। अपमानः जातः चेदपि, तथा चेदपि चिन्ताम् अकृत्वा गर्वादिकं मनसि अस्थापयित्वा इत्यर्थः। अस्थापयित्वा इदानीं गर्वः अहङ्कारः भवति, अहं तु महाजनः अस्मि, मम अपमाननं कृतवन्तः, तस्य बहु गर्वः भवति। गर्वं सर्वं मनसि न करणीयं, तस्मिन् समये यत् करणीयं तत् करणीयं। गर्वादिकं मनसि न स्थापयित्वा, अस्थापयित्वा अथवा अभिधाय अकृत्वा इति। मानं कृत्वा तु पृष्ठतः, मानम् इत्युक्ते अत्र गर्वः इत्यादि अर्थः वक्तुं शक्यते। तत्सर्वं मनसि अविचिन्त्य पृष्ठतः कृत्वा इत्युक्ते इदानीं सद्यकाले तस्य पार्श्वे स्थापयित्वा स्वकार्यम् उद्धरेत्। प्राज्ञः स्वीयं कार्यं, स्वकीयं कार्यं साधयेत्, तेन साधनीयं, तस्मिन् समये कर्तव्यं, नो चेत् सः प्राज्ञः न भवति। यदि न करोति प्राज्ञः न भवति। कार्यहानिः तस्य मूर्खतां द्योतयति। यदि तस्मिन् समये यद् करणीयं कार्यं न करोति तर्हि तस्य मूर्खता भवति, सः मूर्खः भवति, अपि तु प्राज्ञः न भवति। अतः एव एकं सुभाषितम् अस्ति, गतं न चिन्तयेत् प्राज्ञः इति। प्राज्ञः इति अस्य श्लोकस्य न एतत्, प्राज्ञः चेत्, धीमान् बुद्धिमान् चेत् सः किं कुर्यात्, गतं न चिन्तयेत्। गतम् इत्युक्ते भूतकालः, यद् यद् जातं, ह्यः वा परह्यः वा गतमासे गतवर्षे किमपि जातं, ओ एवं जातं किल इति चिन्तां कृत्वा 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 तिष्ठति चेत् किं भवति, तस्यैव मनक्लेशः भवति, शरीरक्लेशः भवति। अतः गतं न चिन्तयेत् कः, प्राज्ञः। यदि बुद्धिमान् अस्ति गतं यद् अभवत् तद्विषये चिन्ता न कर्तव्या। सम्प्रति अधुना इदानीं किं करणीयम् इति चिन्तनीयं, तदेव बुद्धिमतः लक्षणं। बुद्धिमान् यः अस्ति तस्य लक्षणम् इति यत् स एव अर्थः अत्रापि अस्मिन् श्लोकेऽपि द्योत्यते, दृश्यते इत्यर्थः। अपमानं पुरस्कृत्य, अपमाननं जातं चेदपि गर्वः अहङ्कारः तत्सर्वं पार्श्वे संस्थाप्य स्वकार्यम् उद्धरेत् प्राज्ञः। वयं देवस्य समीपे वयम् एवमेव चिन्तयामः, परन्तु मनुष्याणां समीपे एवं न चिन्तयामः। तत्र अस्माकं गर्वस्य प्रश्नः भवति, अहङ्कारस्य प्रश्नः भवति, प्रेस्टीज् प्रश्नः भवति। भगवतः समीपे वयं सर्वम् उद्घाट्य निवेदयामः। तथा अत्र प्राज्ञः बुद्धिमान् किं कुर्यात् इत्युक्ते गर्वादिकम् अहङ्कारः यत्किमपि चेदपि पार्श्वे संस्थाप्य तस्मिन् क्षणे स्वकीयं कार्यं, यत् उद्दिष्टं कार्यमस्ति तत् साधयेत्। एतदेव प्राज्ञस्य लक्षणं। यदि न करोति कार्यध्वंसः भवति, कार्यहानिः भवति, तद् तस्य मूर्खतायै भवति, तस्य मूर्खतां दर्शयति इति तात्पर्यम्। एवं
अपमानं पुरस्कृत्य मानं कृत्वा तु पृष्ठतः स्वकार्यम् उद्धरेत् प्राज्ञः कार्यध्वंसो हि मूर्खता कार्यध्वंसः इत्युक्ते नाशः इत्यर्थः तत्र पृष्ठतः कृत्वा इत्यस्य कठिनपदार्थे अविगणय्य गणनाम् अकृत्वा चिन्तनम् अकृत्वा इत्यर्थः नवमः श्लोकः दृष्टः इदानीं दशमं श्लोकं प्रति गच्छामः अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशो बलम् अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुः विद्या यशः बलम् अभिवादनशीलस्य पदविभागः अस्ति अत्र अभिवादनशीलस्य नित्यं वृद्धोपसेविनः वृद्धानाम् उपसेवा सेवा इत्यर्थः वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुः विद्या यशः बलम् एतानि एव चत्वारि आयुः विद्या यशः बलम् एतानि चत्वारि वर्धन्ते कस्य अत्र कठिनपदार्थे यशः इत्यस्य कीर्तिः इति दत्तम् अन्य सर्वं सरलम् अस्ति इति मत्वा इति धिया बहु न दत्तम् अत्र अभिवादनशीलस्य अन्वयं पश्यामः अभिवादनशीलस्य नित्यं वृद्धोपसेविनः तस्य इति अत्र अस्ति तस्य इत्युक्ते कस्य यः अभिवादनं करोति यः नित्यं वृद्धानां सेवां करोति तस्य जनस्य इत्यर्थः तस्य वर्धन्ते अधिकानि भवन्ति अभिवृद्धिः भवति प्रगतिः भवति किम् आयुः विद्या यशः बलम् एतानि चत्वारि तस्य वर्धन्ते तस्य इत्युक्ते यः सर्वदा अभिवादनशीलः अस्ति अभिवादनम् इत्युक्ते नमस्कारः अत्र भावार्थः अस्ति एकवारं पठामः यः जनः सुशीलः विनयशीलः च भवति शीलः इत्युक्ते शीलमिति एकः स्वभावः अथवा अभ्यासः अभिवादनमेव तस्य शील स्वभावः सर्वदा ज्येष्ठाः लभ्यन्ते चेत् गौरवं ददाति तादृशः अभिवादनम् अभिनन्दनम् इति अभिनन्दनं वयं कंग्राचुलेशन्स् इति वदामः अभिनन्दनं भवति एतद् अभिवादन यः नमस्कारं करोति गौरवं ददाति विनयं दर्शयति सः अत एव अत्र यः जनः सुशीलः सुष्ठु स्वभाववान् विनयशीलः च भवति इति तात्पर्यम् अभिवादनशीलस्य नित्यं प्रतिदिनं सर्वदा वृद्धोपसेविनः वृद्धानाम् इत्युक्ते एतदेव एज् केटेगरी इति तत्र तथा नास्ति ज्येष्ठानाम् इति वक्तुं शक्यते वृद्धानां वयसा वृद्धानाम् उपसेवां करोति उपसेवा इत्युक्ते सेवा सदा ज्येष्ठानाम् अभिवादनं करोति गौरवं तान् सगौरवं सत्करोति इति अत्र अभिवादनशीलस्य इत्यस्य एतावदर्थं वक्तुं शक्नुमः यः जनः सुशीलः विनयशीलः च भवति सदा ज्येष्ठानाम् अभिवादनं करोति तान् सगौरवं सत्करोति इति अभिवादनशीलस्य यः करोति इति नित्यं वृद्धोपसेविनः प्रतिदिनं वृद्धानां सेवां करोति सेविनः इति षष्ठी विभक्तिः सेविनः तस्य जनस्य इति वृद्धोपसेविनः इति षष्ठी विभक्ति षष्ठी एकवचनं वृद्धानां सेवां करोति तस्य जनस्य इति नास्ति श्लोके तस्य आयुः विद्या कीर्तिः बलम् आयुः इत्युक्ते आयुष्यम् एज् विद्या कीर्तिः यशः बलं च वर्धन्ते तानि वर्धन्ते बहुवचनम् अत्र अभिवादनशीलः यः विनयशीलः सुशीलः भवति गुणवान् भवति सद्गुणी भवति तस्य
वृद्धानां सेवां यः करोति तस्य एतानि वर्धन्ते। आयुः वर्धते, विद्या वर्धते, यशः वर्धते, बलं च वर्धते, वर्धन्ते। अभिवादनशीलस्य इति षष्ठी विभक्तिः अकारान्तः। अभिवादनशीलः यः अस्ति तस्य। वृद्धोपसेविनः, अत्र वृद्धोपसेविन् नकारान्तः पुल्लिङ्गः। वृद्धोपसेविन् इति शब्दः। वृद्धोपसेवी, वृद्धोपसेविनौ, वृद्धोपसेविनः इति प्रथमा बहुवचनं। किन्तु अत्र षष्ठी एकवचनं। तस्य इत्यस्य विशेषणं। वृद्धस्य सेवां यः करोति तस्य, वृद्धोपसेविनः इति षष्ठी एकवचनं। तस्य चत्वारि इति संख्याकम्। एतानि चत्वारि आयुः, विद्या, यशः, बलं वर्धन्ते। वर्धन्ते इति लट्लकारः, तन्नाम वर्तमानकालः, प्रथमपुरुषः, बहुवचनं। चत्वारि सन्ति, आयुः, विद्या, यशः, बलम्, अतः चत्वारि बहुवचने भवति। एतानि वर्धन्ते। कानि वर्धन्ते? आयुः, विद्या, यशः, बलं च। कस्य वर्धन्ते? अभिवादनशीलस्य, नित्यं वृद्धोपसेविनः तस्य वर्धन्ते इति। वयमेव एवं प्रश्नान् कुर्मः, प्रश्नस्य उत्तरमेव तत्र भवति। सामान्यतः कर्तृपदं, कर्मपदं, कदाचित् कर्म भवति अथवा क्रियापदम् एवं भवति। अवशिष्टं सर्वं विशेषणं भवति। एवं श्लोकपठनं भवति। पुनरपि एकवारं पठ्यते। अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशो बलम्। अत्र आयुः, विद्या, यशः, बलम् एतानि सर्वाणि सुबन्तानि, सुप्रत्ययान्तानि इत्यर्थः। आयुः शब्दः, विद्या इति शब्दः, यशः, बलं। यशः इति कीर्तिः। पूर्वमेव अत्र यशः कीर्तिः इति दत्तमस्ति। एवम् अभिवादनशीलस्य नित्यं वृद्धोपसेविनः तस्य आयुः, विद्या, यशः, बलम् एते चत्वारि वर्धन्ते इति तात्पर्यम्। इदानीं वयम् अग्रिमश्लोकं गच्छामः। एकादशः श्लोकः। एकादशः श्लोकः। अत्रापि एकादशमः इति न वक्तव्यम्। एकादशः, द्वादशः, त्रयोदशः इत्येव भवति। यथा पूर्वं दशमः, नवमः इति भवति, तत्र अग्रे तथा नास्ति। अर्थातुराणां न गुरुर्न बन्धुः। अर्थातुराणां न गुरुर्न बन्धुः। कामातुराणां न भयं न लज्जा। इत्यातुराणां न सुखं न निद्रा। क्षुधातुराणां न शुचिर्न वेला। अर्थातुराणां न गुरुः न बन्धुः। पदविभागः। अर्थातुराणां न गुरुः न बन्धुः। कामातुराणां न भयं न लज्जा। विद्यातुराणां न सुखं न निद्रा। क्षुधातुराणां न रुचिः न वेला। रुचिः न रुचिर्न विसर्गसन्धिः। रुचिः न रुचिर्न। अत्रापि गुरुः न गुरुर्न इति सन्धिः। अन्यत् सर्वं स्पष्टमेव अस्ति। पदविभागः। अर्थातुराणाम् एकं पदम् एतद्। अर्थ आतुराणाम्। अर्थातुराणां न गुरुः न बन्धुः। कामातुराणां न भयं न लज्जा। विद्यातुराणां न सुखं न निद्रा। क्षुधातुराणां न रुचिः न वेला इति पदविभागः। अत्र कठिनपदार्थाः केचन सन्ति। अर्थः इत्युक्ते संस्कृते अर्थः इत्युक्ते वयं मीनिङ्ग् इति एकः अर्थः अस्ति, किन्तु अत्र अर्थः इत्युक्ते ऐश्वर्यं, सम्पत्तिः, धनम् इत्यर्थः। यथा धर्मार्थः कामः मोक्षः इत्युच्यते। कामः इत्युक्ते
इच्छा, क्षुधा, बुभुक्षा, वेला, समयः, आतुरता, उत्सुकता इत्यपि भवति। अत्र इति वक्तुं शक्यते। आतुरालयः इत्युक्ते वैद्यालयः, आतुरः इत्युक्ते रोगः इत्यपि अर्थः अस्ति अत्र। अत्र उत्सुकता इति एतद् एवमपि अस्ति इति अत्र दत्तम्। आतुरालयः इत्युक्ते वैद्यालयः इति भवति, नाम रोगग्रस्ताः तत्र भवन्ति इति, चिकित्सालय इत्यर्थेपि अस्ति आतुरः। अर्थातुराणां सोऽपि कश्चन रोगः इति वक्तुं शक्यते, अथवा उत्साहः, केवलं धनार्जने एव तस्य जनस्य दृष्टिः अथवा उत्साहः। अर्थातुराणाम्, अत्र पश्यन्तु अन्वयः, अर्थातुराणां न गुरुः न बन्धुः विद्यते अथवा अस्ति इत्यर्थः। यः अर्थातुरः अस्ति, केवलं धनसम्पादनमेव, धनसम्पादनैकचित्तः अस्ति, तस्य सः गुरुः इत्यपि न चिन्तयति, बन्धुः इत्यपि न चिन्तयति। सर्वेषां सर्वत्रापि वाणिज्यबुद्धिः एव तस्य मनसि भवति। अतः अर्थातुराणां न गुरुः न बन्धुः। ओ गुरुः अस्ति, बन्धुः अस्ति, एतद्विषये मया वाणिज्यबुद्धिः न दर्शनीया इति सः न चिन्तयति, यतः सः अर्थातुरः अस्ति। धनसम्पादने एव तस्य मनः। कामातुराणां न भयं न लज्जा। यस्य कामः अस्ति, इच्छा, अत्र अन्यापि अर्थाः भवेयुः। यस्य इच्छा, कीदृशी वा इच्छा भवतु, सामान्यतः प्रादेशिकभाषायां कस्मिंश्चित् विशिष्टे अर्थे एव सः यथा इदानीं वात्स्यायनस्य कामशास्त्रम् इत्युच्यते तथा अर्थेव भवति, किन्तु ओवराल् इति वदामः। संस्कृते कामः इत्युक्ते इच्छा। यथा अहमिदानीम् आपणं गन्तुकामः, आपणः इत्युक्ते शाप्, अंगडी, आपणं गन्तुकामः इत्युक्ते अहं गन्तुम् इच्छामि इत्यर्थः। तत्र पठितुकामः इत्युक्ते पठितुम् इच्छामि इत्यर्थः। एवं कामः इत्युक्ते इच्छा। तत्र धर्म, अर्थ, काम, मोक्ष, बहुविधाः इच्छाः भवन्ति, अत एव अत्र इच्छा इति दत्तम्। कीदृशी वा भवतु इच्छा, काम। कामातुराणां न भयं न लज्जा। कुत्रचित् महती इच्छा अस्ति, तत्र कथञ्चित् मया प्राप्तव्यम्, वस्त्रं स्यात्, गृहं स्यात्, धनं स्यात्, किमपि स्यात्। अतः यः तत्रैव मग्नः अस्ति, तस्य भयमपि नास्ति। कोऽपि किमपि चिन्तयेत्, मां दृष्ट्वा हसेत्, अपहसेत्, परिहासं कुर्यात् इति तस्य लज्जा अपि नास्ति। तादृशः कामातुरः। कामातुराणां न भयं, भयमपि नास्ति, लज्जा अपि नास्ति, न विद्यते। लज्जा संकोचः। विद्यातुराणां न सुखं न निद्रा। अत्र कुत्रापि पश्यन्तु क्रियापदं न दृश्यते, अस्ति अथवा विद्यते इति अत्र लिखितम् अस्ति इति अस्माभिः ऊहनीयं। तत् विद्यातुराणां सर्वदा सदा क्षम्यतां विद्यार्जनं कर्तव्यं, विद्या अध्येतव्या इति सदा यः चिन्तयति, सः सुखं वा निद्रां वा न गणयति। निद्रामपि सुखमपि त्यक्त्वा सः विद्यार्जनं करोति, विद्यासम्पादनं करोति। अतः एव विद्यातुराणां न सुखं, सुखमपि न, निद्रापि न। यदि सुखमेव अनुभवति, सदा निद्रामेव कुर्वन् तिष्ठति, तर्हि सः अधिकं विद्यार्जनं कर्तुं न शक्नोति। विद्यायां तथा व्युत्पन्नः भवितुं सः न शक्नोति। अतः तस्य सुखमपि न, तस्य निद्रापि न, यः विद्यातुरः अस्ति। क्षुधातुराणां, यस्य, क्षुधा इत्युक्ते बुभुक्षा, यस्य अत्यन्तं बुभुक्षा अस्ति, इदानीं भोजनं करणीयं, सोढुं न शक्यते, क्षुधा अस्ति, तस्य यत्किमपि दीयते चेदपि तदा तस्य रुचिः वा समयं वा सः न पश्यति।
वयं किं कुर्मः? वयं मध्यरात्रे उत्थाय भोजनं न कुर्मः। भोजनस्य इति कश्चन समयः निर्दिष्टः भवति, प्रातः, मध्याह्ने, रात्रम् इति। किन्तु यः नितरां बुभुक्षितः अस्ति सः समयं न गणयति, रुचिमपि न पश्यति, अत्र लवणं नास्ति, अत्र आम्लं नास्ति, अत्र माधुर्यं नास्ति इत्यपि सः न पश्यति। तस्य केवलं खादनमेव आवश्यकं तदा तस्मिन् समये। अतः क्षुधातुराणां बुभुक्षा रतस्य रुचिः अपि न, वेला अपि न। वेला इत्युक्ते समयः इति न। अर्थातुराणां गुरुः न, बन्धुः न, कामातुराणां भयं न, लज्जा न, विद्यातुराणां सुखं न, निद्रा न, क्षुधातुराणां रुचिः न, वेला न इति अस्य अस्य भावार्थः। ये धनसम्पादने उत्सुकाः वर्तन्ते तेषां गुरुः बन्धुः इति वा भावना न भवति। ये धनसम्पादने उत्सुकाः वर्तन्ते, अर्थातुराः इत्युक्ते धनसम्पादने निरताः इत्यर्थः। तेषां गुरुः बन्धुः इति भावना न भवति। सदा वाणिज्यदृष्टिः एव भवति तेषाम्। वाणिज्यं नाम बिसिनेस्, धनं सम्पादनीयम् अधिकं, तत्रैव तेषां दृष्टिः भवति। कामे उत्सुकानां कस्मादपि जनात् भयं लज्जा वा न भवति। विद्यार्जने तत्पराः, अर्जनं नाम सम्पादनं, सञ्चयः, सङ्ग्रहः। विद्यार्जने तत्पराः निद्रां सुखं च अविगणय्य, अविगणय्य नाम ते गणनां न कुर्वन्ति, तद्विषये चिन्तामेव न कुर्वन्ति। इदानीं बहु निद्रा बाधते, मया निद्रा करणीया इति न। ते विद्यार्जने तत्पराः अहोरात्रं परिश्रमं कुर्वन्ति। अहोरात्रम् इत्युक्ते दिवानिशं, डे अण्ड् नैट् इति वदामः खलु। अहः इत्युक्ते दिनं, रात्रि इत्युक्ते अहोरात्रं, दिवा अहर्निशम् इति अर्थः। परिश्रमं कुर्वन्ति, निरन्तरं परिश्रमं कुर्वन्ति विद्यार्जने तत्पराः। ये नितरां बुभुक्षिताः वर्तन्ते सन्ति ते रुचिं समयं वा न पश्यन्ति। इदानीम् आहारः लभ्यते चेत् निर्धनाः भवन्ति, आहारः लभ्यते चेत् अनुक्षणं खादनमेव, तत्र रुचिदर्शनं वा समयदर्शनं वा नास्ति, केवलं भक्षणमात्रम्। एतदेव क्षुधातुराणां न रुचिः न वेला। एवम् अर्थातुराणां गुरुः न, बन्धुः न, कामातुराणां भयं न, लज्जा न, विद्यातुराणां सुखं न, निद्रा न, क्षुधातुराणां रुचिः न, वेला न। केषां गुरुः न, बन्धुः न इति प्रश्नं कर्तुं शक्यते। अर्थातुराणां गुरुः न, बन्धुः न, केषां भयं न, लज्जा न, कामातुराणां भयं नास्ति, लज्जा नास्ति, विद्यातुराणां सुखं नास्ति, निद्रा नास्ति, क्षुधातुराणां रुचिः न, वेला न इति अस्य श्लोकस्य भावार्थः। अर्थातुराणाम्, अर्थातुराः इति पुल्लिङ्गम्। अर्थातुराः तत्र षष्ठी बहुवचनम्। अर्थातुराणां, न इति अव्ययं, गुरुः इति पुल्लिङ्गं, पुनः न इति अव्ययं, बन्धुः एकवचनं पुल्लिङ्गं, अर्थातुराणां, कामातुराणां, विद्यातुराणां, क्षुधातुराणां सर्वमपि षष्ठी बहुवचनं। भयम् इति नपुंसकलिङ्गं, लज्जा इति स्त्रीलिङ्गं, सुखम् इति नपुंसकलिङ्गं, निद्रा इति स्त्रीलिङ्गं, रुचिः इति स्त्रीलिङ्गं, वेला इति स्त्रीलिङ्गम्। एवम् अत्र प्रायः एतत् जानन्ति, तथापि मया एकवारम् उक्तम्। एवञ्च अस्य श्लोकस्य तात्पर्यम् अस्माभिः दृष्टम्। यस्य धनसम्पादने उत्सुकता भवति तेषां गुरुः इति गौरवं, बन्धुः इति आत्मीयता इति भावना न भवति, सर्वदा वाणिज्यदृष्टिरेव भवति।
कामे उत्सुकानां कस्मादपि भयं लज्जा च न भवति ते यद् करणीयं तद् कुर्वन्ति एव विद्यार्जने तत्पराः निद्रां सुखं च अविचिन्त्य अविगणय्य अहोरात्रं दिवा निशम् अहर्निशं परिश्रमं कृत्वा अध्ययनं कुर्वन्ति ये नितरां बुभुक्षिताः सन्ति नितराम् इत्युक्ते अत्यन्तं बुभुक्षिताः वर्तन्ते ते रुचिं समयं वा न पश्यन्ति तदा आदौ भक्षणमेव इति अस्य श्लोकस्य तात्पर्यं भावार्थः इदानीम् अग्रिम श्लोकं वयं गच्छामः 12 श्लोकः क्षम्यतां भगिनी भगिनी भवत्याः ध्वनिः पुनः न्यूनः अभवत् अन्येपि न शृण्वन्ति वा यामिनी भगिनी भवती श्रोतुं शक्यते वा आं महोदय श्रोतुं शक्यते किञ्चित् क्षीणमस्ति आम् आं भगिनी मया तु न ज्ञायते खलु अस्तु इदानीं श्रूयते वा आम् आं महोदय सम्यक् अस्ति तर्हि मम कथनमेव मन्दमासीत् वा इति अहं न जानामि अस्तु पश्यामः इदानीं सम्यक् श्रूयते आम् आं महोदय सम्यक् अस्ति इदानीम् अस्तु अहिंसा सत्यमस्तेयं शौचमिन्द्रियनिग्रहः एवं सामाजिकं धर्मं चातुर्वर्ण्ये ब्रवीन्मनुः इति अहिंसा सत्यम् अस्तेयं शौचम् इन्द्रियनिग्रहः एवं सामाजिकं धर्मं चातुर्वर्ण्ये अब्रवीत् मनुः पुनरपि पदविभागः अहिंसा सत्यम् अस्तेयम् अत्र सत्यमस्तेयम् इति न पठनीयम् सत्यम् अस्तेयम् एतदर्थं वयं कदाचित् वदामः दश राम शरा इति अस्ति चेत् दशरा मशरा इति पदविभागः न करणीयः इति दश राम शरा दश इत्युक्ते दशसङ्ख्या राम इत्युक्ते रामः शरः इत्युक्ते बाणः कदाचित् अर्थं न जानीमः चेत् दशरा मशरा इत्युक्ते कोऽपि अर्थः न भवति अत एव सत्यम् अत्र एवम् उदाहरणम् उक्तं मया सत्यम् अस्तेयम् सत्यमस्तेयम् इति न सत्यम् अस्तेयम् अत एव अत्र पदविभागः क्रियते सत्यम् अस्तेयं शौचम् इन्द्रियनिग्रहः शौचम् इन्द्रियनिग्रहः अत्र अस्ति पदविभागे एवं सामाजिकं धर्मं चातुर्वर्ण्ये अब्रवीत् मनुः चातुर्वर्ण्ये अब्रवीत् मनुः पदत्रयमस्ति अत्र चातुर्वर्ण्ये अब्रवीत् इति सन्धिः पूर्वरूप अब्रवीत् मनुः इति पुनरपि अनुनासिकसन्धि अब्रवीत् मनुः अब्रवीन् मनुः मनुः इत्युक्ते मनुमहर्षिः मनुस्मृति कर्ता अहिंसा सत्यम् अस्तेयं शौचम् इन्द्रियनिग्रहः एवं सामाजिकं धर्मं चातुर्वर्ण्ये अब्रवीत् मनुः कठिनपदार्थः अब्रवीत् इति अवदत् इति दत्तमस्ति उक्तवान् कः उक्तवान् मनुः उक्तवान् किम् उक्तवान् सामाजिकधर्मम् उक्तवान् कदा उक्तवान् चातुर्वर्ण्य सन्दर्भे चत्वारः वर्णाः इति यद् उच्यते वर्णाः इत्युक्ते कलर् न वर्णः तथा न अत्र ज्ञायते चातुर्वर्ण्ये कथनसमये एतद् उक्तवान् सः कः उक्तवान् मनुः इति तात्पर्यं पुनरपि पठामः अत्र मनुः चातुर्वर्ण्ये सामाजिकं धर्मम् एवम् अब्रवीत् किमिति अहिंसा सत्यम् अस्तेयं शौचम् इन्द्रियनिग्रहः इति सः उक्तवान् अब्रवीत् इत्युक्ते उक्तवान् कः उक्तवान् मनुः भावार्थं पठित्वा पुनरपि आगच्छामः श्लोकं प्रति
सामाजिकः धर्मः नाम कः? धर्मः इत्युक्ते कर्तव्यम् इति वक्तुं शक्नुमः। सामाजिकः धर्मः नाम कः इत्युक्ते किम् इति चेत् मनुः चातुर्वर्ण्यसम्बन्धितया, चत्वारः वर्णाः सन्ति खलु, जानन्ति भवन्तः चत्वारः वर्णाः के? अन्ते कदाचित् प्रश्नेषु पृच्छेयुः तत्र किं ब्राह्मण क्षत्रिय वैश्य शूद्र इति एवं चतुर्वर्णाः सृष्टाः। तत्र इदानीं वयं समाजे स्वस्य स्वस्य स्वार्थनिमित्तं भिन्नभिन्नरूपेण तस्य उपयोगं कुर्वन्ति, किन्तु तेषां कर्मणः अनुसारं तथा विभागः अभवत्। तत्र चातुर्वर्ण्यसम्बन्धितया चतुर्वर्णसम्बद्धैः सर्वैः चतुर्वर्णसम्बद्धाः ये सन्ति नाम सर्वेपि जीविनः, सर्वे मनुष्याः, सर्वैः करणीयतया सर्वेपि एतत् कुर्युः, करणीयम् अवश्यं। किम् उक्तवान्? इत्थम् अवदत्। इत्थम् इत्युक्ते एवम्, अहिंसा, हिंसा न करणीया, न हिंसा अहिंसा, नै समासः। अहिंसा, सत्यवाक्यपरिपालनम्, सत्यम्, श्लोके अस्ति अहिंसा सत्यम्, सत्यम् इत्युक्ते असत्यं न वक्तव्यं, सत्यवाक्यपरिपालनम्। अस्तेयम्, स्तेय इत्युक्ते चौर्यं, चौर्यं न करणीयं, चौर्य अकरणम् अस्तेयम्। शौचं, शुचित्वपालनं, शुचित्वं नाम किम् इति प्रश्नः। किं वयं फेनकं सोप् स्थापयित्वा शुद्धं स्नानं कुर्मः चेत् शुचिः भवति वा? तद् भवेत् प्रतिदिनं स्नानं, किन्तु मनसा शुचित्वं भवेत्, अन्यस्य अहितं न आचरणीयं, सर्वत्र शुचित्वं पालनीयम्, उत्कोचः न स्वीकरणीयः। उत्कोचः इत्युक्ते सर्वकारीयकार्यालयेषु यथा फीस् विना अन्यदपि किञ्चित् धनं स्वीक्रियते स्वनिमित्तं, सः उत्कोचः इत्युच्यते। तत्सर्वमपि शुचित्वपालनं न तत्। अतः शुचित्वपालनम्, इन्द्रियनिग्रहः, पञ्चेन्द्रियाणि यानि सन्ति तस्य निग्रहणं, नियन्त्रणं, कंट्रोलिंग, एतत् सर्वमपि सर्वेण अपि मनुष्येण करणीयम् इति मनुः उक्तवान् अस्ति। केवलं ब्राह्मणाः एव कुर्युः इति न, क्षत्रियाः एव इति न, सर्वैः अपि एतत् करणीयम्। एषः सामाजिकः धर्मः। सामाजिकः इत्युक्ते वयं सर्वे समाजे स्मः। समाजः नाम कः? जनानां समूहः, सः समाजः। समाजस्य सम्बद्धं सामाजिकं, समाजस्य इदम् अतः सामाजिकमिति। एवं समाजः नाम तथा वयं सर्वे समाजे स्मः, सोसैटी इति उच्यते। तथा एषः अस्माकं कश्चन सामाजिकः धर्मः। सामाजिकः धर्मः नाम कः इत्युक्ते अहिंसा, हिंसा न कर्तव्या, सत्यपालनं कर्तव्यं, चौर्यं न करणीयं, शुचित्वं पालनीयम्, इन्द्रियनिग्रहश्च करणीयः। एतत् सर्वमपि कः उक्तवान्? मनुः अब्रवीत्, मनुः अवदत्। एतत् सर्वम् एषः अस्माकं सामाजिकः धर्मः इति मनुः उक्तवान् अस्ति। अतः वयं तेन उक्तं सर्वमपि वयं पालयन्तः स्मः वा न वा इति अस्माभिः आत्मावलोकनं करणीयम्। आत्मनः अवलोकनम् इत्युक्ते स्वस्य स्वस्य अवलोकनम् इति करणीयमस्ति। किं किं वयं कर्तुं कुर्वन्तः स्मः इति। अहिंसा, सत्यम्, अस्तेयम्, अस्तेयम् इत्युक्ते चौर्यं न कर्तव्यम् इत्यर्थः। स्तेयम् इत्युक्ते शौचम् इत्युक्ते शुचित्वम्, इन्द्रियनिग्रहः, इन्द्रियनियन्त्रणं, पञ्चेन्द्रियाणि भवन्तः जानन्ति। एवं चातुर्वर्ण्ये मनुः सामाजिकं धर्मम् अब्रवीत्। सामाजिकधर्म नाम कः इति मनुः चातुर्वर्ण्यसम्बन्धितया चतुर्वर्णसम्बद्धैः सर्वैः अपि। अतः यः कश्चन जनः एतेषु चतुर्षु वर्णेषु कुत्रापि वा अन्तर्भवति एव, पञ्चमः इति पुनः अन्यः नास्ति। अतः सर्वैः अपि एतत् करणीयमस्ति, करणीयम् इति इत्यतः एवम् अवदत्, एवम् उक्तवान्। अहिंसा, सत्यवाक्यपरिपालनं, चौर्याकरणं, शुचित्वपालनम्, इन्द्रियनिग्रहः च
सर्वैः करणीयः अस्ति इति मनुः उक्तवान् अस्ति। अब्रवीत् इति भूतकालः क्रियापदमस्ति। अब्रवीत् भूतकालः, तन्नाम लङ् लकारः प्रथमपुरुषः एकवचनं। मनुः इति कर्तृपदम्। मनुः अब्रवीत्। मनुः किम् अब्रवीत्? सामाजिकं धर्मम् अब्रवीत्। कथम् अब्रवीत् इत्युक्ते एवम् अब्रवीत्। कदा इति पृष्टे सति एवं सामान्यतः अन्वयरचना इति उच्यते। तस्य प्रत्येकस्यापि पदं श्लोके यानि पदानि आगतानि तेषु पदेषु अथवा तानि पदानि उत्तररूपेण प्राप्तव्यानि चेत् प्रत्येकस्यापि प्रश्नः करणीयः। प्रश्नः कृतः चेत् तदुत्तरं लभ्यते, तदा इतोपि अस्माकं स्पष्टं भवति। परन्तु अत्र अलं पर्याप्तं भवद्भिः ज्ञायते इति अहं चिन्तयामि। इदानीम् अद्य 4 श्लोकाः पठिताः। श्वः पुनरपि पठामः। कोऽपि प्रश्नः अस्ति चेत् अद्य इतोपि अस्माकं 10 निमेषः समयः अस्ति। यामिनी भगिनी वदति वा? यामिनी? आं महोदय, वदामि। कोऽपि सामान्यतः मम एकं निवेदनं, सर्वेपि वयमत्र भागं गृह्णीमः। किमपि अस्तु, सम्यक् ज्ञातं चेत् सन्देहः नास्ति चेत् प्रष्टव्यमिति नास्ति। अन्येभ्यः अपि अवसरः भवतु, अन्येपि पृच्छन्तु यत् किमपि प्रष्टव्यमस्ति चेत् इति एकं निवेदनम्। अत्यन्तं सरलमस्ति, बहु विषयाः न सन्ति। पूर्णिमा महोदय। वदतु भगिनि। पूर्णिमा भगिनी? मानस महोदय, I am not able to. आं भगिनी। That option is not coming here. एकक्षणम्। भरत्। नमो नमः महोदय। नमः भरत् महोदय, अहं तद् दृष्टवती, भवान् गतकक्षायां पृष्टवान्। कदाचित् भवानपि तत्र ग्रन्थान् अवलोकितवान्। अद्य लिखित्वा अहं तत्र आनीतवान्। सत्यं, विभवः इत्यस्य प्रश्नः आसीत् खलु तस्मिन् दिने। अच् प्रत्ययः अस्ति। अच् प्रत्ययः अस्ति। आमां, मयापि दृष्टम्। अद्य भवान् वक्तव्यः इति अहमपि स्वीकृत्य आनीतवती। तत्र सन्निहित इति धातु अस्ति। आमां, धाय्। तत्र सम् उपसर्गपूर्वकं नी अपि अस्ति। सम् नी दुधाय् धारणपोषणयोः इति धातुः। तत् प्रत्ययः दधातेरि इति सूत्रम्। अस्तु, सूत्रम्। इदानीं कदाचित् अन्येषां बहु टेन्शन् भवेत्, अनन्तरं वयं सूत्रं न जानीमः इति, अतः अहं सूत्रं न उक्तवती। उच्छेदि, प्रातिपदिक इस् उच्छेदिन्। तत्र उदु छिदिर् विदारणे उदिच्छिद् इनि प्रत्ययः, घञ् प्रत्ययः अस्ति वस्तुतः। छेदः इत्यत्र घञ् प्रत्ययः अस्ति। उच्छेदः इत्यत्र अत्र तु उच्छेदि अस्ति किल? आमाम्, अत्र उच्छेदि अस्ति, सत्यं। प्रातिपदिकम् उच्छेदिन् भवति इति तद् अस्तु। अपि च अन्यत् किमपि, स्वर्ग्यम् इति भवान् कः पृष्टवान्? स्वर्ग्यं, तत्र ण्यत् नास्ति, यत् प्रत्ययः। ण्यत् भवेत् अचोनिति इति वृद्धि भवितुम् अर्हति किल? सत्यं, तत्र वृद्धिः नास्ति, तदा यत् प्रत्ययः भवितुम् अर्हति। यत् प्रत्ययः अस्ति। अद्य अहिंसा सत्यमस्तेयं अस्य श्लोके वर्ण्य
इति शब्दः चातुर्वर्ण्य इति एकक्षणं मम इदानीं सामाजिकं धर्मं चातुर्वर्णे अब्रवीत् मनुः इति अस्ति किल। वर्ण इति शब्दः अस्ति, वर्ण्य किम्? वदतु महोदय। द्वादश श्लोके सुभाषिते तत्र वर्ण इति शब्दं किल, वर्ण्य किम्? वर्णस्य इदं वर्ण्यं भवति सर्वदा। तत्र कः तत्र इदम् इत्यस्य कः प्रत्ययः इति न स्मरामि, द्रष्टव्यं। यथा इदानीं भवितुमर्हति वर्ण्यम् इति किमिति नेत्येव भवितुमर्हति। तत् तत्र किं सूत्रमिति द्रष्टव्यम्। आदिवृद्धिः भवति वा इति। वृद्धिः चेत् पुनः आर् इति भवति, अर् इति न भवति। गुणः चेदेव अर् भवति, अतः तद् द्रष्टव्यं। परन्तु वर्ण्यम् इत्युक्ते वर्णसम्बन्धितया इति सम्बन्धार्थे तस्य इदं। यथा इदानीम् अत एव चतुर्वर्ण इति भवति खलु, अत एव चातुर्वर्णः अभवत् तत्। चतुर् इति प्रातिपदिकम् अन् प्रत्यय तद्धितन् चातुर् इति भवति किल। यथा इदानीं समाजस्य इदं सामाजिकम् इति भवति खलु, तथा इदम् एतद् अहं तथा न मम व्याकरणशास्त्रं तत् सर्वं बुद्धौ नास्ति ते प्रत्ययाः। मम तु साहित्यशास्त्रम्, अलङ्कारशास्त्रम्। अतः तद् द्रष्टव्यं किं सूत्रं कः प्रत्ययः इति। परन्तु तस्य सम्बद्धं तस्य इदम् इति भवितुमर्हति। इदम् इति वर्ण्यम्। आम् तदा नेत्येव भवितुमर्हति। भवेत्, द्रष्टव्यं। किन्तु एवं किम् एवम् ऊहां कृत्वा करणापेक्षया तद् दर्शनवरं ग्रन्थपरिशीलनं वरम् इति अहं चिन्तयामि। तद् दृष्ट्वा भवानपि पश्यतु। अहं पश्यामि। अस्तु। वेला इत्यत्र वेल्रुचलने धातु किल। न स्मरामि महोदय, मुखे नास्ति मम, द्रष्टव्यं। वेला इति तु समयः इति अस्मिन् अस्ति। चलति, समयः चलति इत्यपि अर्थः भवितुमर्हति। गत्यर्थक एव भवितुमर्हति। आम्, वेल्रुचलने अच् धातु अजाद् टाप् प्रत्ययः भवितुमर्हति। ओके, धन्यवादः। प्रश्नः कृपया अन्ये कोऽपि पृच्छतु। ಇದು ಮನಸ ನೀವು ಮಾಡ್ತಿದ್ದೀರಾ ಅಥವಾ ಯಾಮಿನಿ ಅವರು ಮಾಡ್ತಾರಾ ಇಲ್ಲಿ? अहमपि अस्मि भगिनी। यामिनी भगिनी भवती कर्तुं शक्यते वा इदानीं? I'll do महोदय। भरत् समाप्तं भगिनी, तस्य समाप्तम् अन्यः। भरत् महोदय समाप्तं भगिनी। Okay, sorry. I finished mine. Yeah. Okay, sorry. अन्येभ्यः अवसरं दद्मः। जयराम महोदय, please unmute yourself. कृपया अन्ये ये न पृष्टवन्तः गतकक्षायामपि तेषाम् अवसरः न प्राप्तः, तादृशान् जयराम महोदय। नमस्ते महोदय, जयराम महोदय। नमस्ते। नमस्ते। नवमे श्लोके मम एकः प्रश्नः अस्ति, कृपया नवम तत्र स्वकार्यम् इति पदमस्ति। तत्र अस्माकं मातृभाषायां तु स्वकार्यम् इति पदस्य रहस्यम् इति अपि अर्थः अस्ति। महोदय तमिळ् प्रभावः न संस्कृतभाषा अहं जानामि एतद् रहस्यं न स्वकार्ये तत् पदं मया श्रुतम् आसीत् मम PhD काले। तद् स्वस्य कार्यं स्वस्य कार्यं तु मया अवगतं। तत्र मम प्रश्नः अस्ति, संस्कृतभाषायां स्वकार्यम् इति पदस्य रहस्यम् इत्यपि अर्थः अस्ति वा इति न वा इति मम प्रश्नः। भवान् दृष्ट्वा आगच्छतु। किन्तु एतद्
स्वकार्य इति अहं स्मरामि मम PhD पुस्तकं स्वस्य कार्यमित्येव तत्र शृणोतु तद् स्वकार्य बस् इति अस्ति नाम यथा इदानीं राज्येषु गवर्मेण्ट् बस् भवति खासगी प्रैवेट् बस् भवति खलु तत् स्वकार्य इति मम स्मरणमस्ति अहं तत् पदम् उल्लेखं कृतवती मम ग्रन्थे तमिळ् भाषायां वा मलयाळ वा इति किमपि अस्ति तेषां मातृभाषायाम् इति मम स्मरणम् अग्रिमकक्षायाम् अहं दृष्टवती अपि च अत्र स्वस्य कार्यमित्येव अत्र अवगतम् अस्तु अस्तु कार्यध्वंसः इति पदं तत्र अस्ति अत्र ध्वंसः इत्युक्ते ध्वंसनम् इत्येव नाशः न ध्वंसनम् इत्येव अर्थः अस्ति खलु आमां सत्यम् आमां ध्वंसनमित्येव ल्युट् प्रत्ययः अनम् इति वदति चेत् युवोरनाकौ इति अनाक आदेशः भवति ल्युट् प्रत्ययः चेत् सर्वेषां धातूनामपि ल्युट् प्रत्ययः करणं गमनं लेखनम् इति अन इति भवति तदा ध्वंसनम् इति भवति यदि सः प्रत्ययः भवति अत्र ध्वंसो यतः अत्र इदानीं छन्दोभङ्गः न भवेत् खलु छन्दः अपि आश्रयणीयम् अत्र श्लोके कार्यध्वंसो हि मूर्खता अपि च पुरस्कृत्य इति पदं तु अहं सर्वदा मया दृष्टं तत्र एक्साक्ट् मी अर्थः का पुरस्कृत्य इत्युक्ते पुरस्कारं कृत्वा इत्युक्ते न इदानीं तत्र किञ्चिदिव अर्थभेदः भवितुम् अर्हति यतः इदानीं पुरस्कारः दीयते खलु तथा तद् अग्रे कृत्वा इति ता पुरस्कारं ददाति तत् पुरस्कृत्य इति न वस्तुतः कृत्य इति तत्र ल्यप् प्रत्ययः न अहं सम्यक् न स्मरामि ल्यप् सदृशं यथा अलङ्कृत्य पुरस्कृत्य एवं तत्र एक्सेप्टेड् इति अर्थः भवति वा स्वीकृत्य इति अपि अर्थः अस्ति वा तत्र पुरस्कृत्य तथापि तत्र किञ्चित् सन्दर्भानुसारम् अर्थः गृहीतव्यः यथा इदानीम् अत्र वस्तुतः अपमानं पुरस्कृत्य इत्युक्ते सत्यम् अपमानं जातम् अस्तु भवतु मम इति सः अस्तु यः कोऽपि किमपि वदति चेत् मदीयं किं गच्छति अहं सम्यक् अस्मि अस्तु एक्सेप्ट् करोतु सः इति पुरस्कृत्य अथवा कदाचित् अन्यसन्दर्भे भिन्नार्थः अपि भवितुम् अर्हति यथा इदानीं किं वदामः सन्दर्भानुसारम् अर्थः स्वीकरणीयः इति वदामः खलु यथा किं वदामः ब्राह्मण इत्यस्य अन्य अस्ति खलु द्विजः द्विः जायते इति परन्तु एवं परन्तु तत्र पक्षिणः अपि द्विजः इति अस्ति खलु इदानीं मध्याह्ने भोजनार्थं द्विजः आगच्छति इत्युक्ते पक्षी आगच्छति तत्र इत्युक्ते सन्दर्भानुसारं इत्युक्ते एवं कदाचित् तत्र यथा इदानीम् उपसर्गेण धात्वर्थो बलादन्यत्र नीयते विहाराहार संहार एतद् परिहारवत् इति अस्ति खलु तत्र तु एतद् किम् उपसर्ग कदाचित् अर्थमेव पुरस्करोति कदाचित् विरुद्धार्थं करोति कदाचित् तमेव अर्थं प्रकर्षेण करोति यथा विशति प्रविशति समानः अर्थः कदाचित् भवति पुनः कः अर्थः इति अतः कदाचित् अत्र पुरस्कृत्य इत्यत्र अहं किं वक्तुम् उद्युक्ता इत्युक्ते अपमानं पुरस्कृत्य अस्तु अभवतु कः कोऽपि वदति चेत् मम किं गच्छति एक्सेप्ट् कुर्मः अङ्गीकुर्मः अथवा अन्यत्र कदाचित् सः पुरस्कृतः सः अकाडेमी प्रशस्तिः आगता प्रशस्त्या सः पुरस्कृतः पुरस्कारं प्राप्तवान् सः इत्यपि पुरस्कारं प्राप्तवान् इति भवति वा द्रष्टव्यं तद् एवमपि अन्यार्थः अपि भवितुम् अर्हति वा इति एवम् अपि च अत्र मानम् इति मानम् इत्युक्ते अभिमानम् अस्माकं महोदय प्रादेशिकभाषायां कन्नडभाषायां मनमर्यादा इल्वा इति पृच्छन्ति इत्युक्ते वस्तुतः तद् अन्य अर्थे वदन्ति परन्तु मान इत्युक्ते संस्कृतपदं मान इत्युक्ते गौरवं भवतः गौरवं नास्ति वा एव न मम प्रश्नः अस्ति अभिमानम् इत्यपि वक्तुं शक्यते न तत्र अभि इति उपसर्गः चेत् अस्मिन् सन्दर्भे
अस्मिन् प्रसङ्गे हा मम प्रश्नः अस्ति अभिमानं स्वस्य अभिमानं पृष्ठतः कृत्वा इति वक्तुं शक्यते शक्यते अभिमानम् अत्र तदेव अभिमानमिति न अत्र तु छन्दः ईगो ईगो इति आमाम् ईगो ईगो गर्वः अहं गर्वः ईगो ईगो पृष्ठतः कृत्वा तदेव एतद् समाजे बहुवारं सर्वेषां भवति एतद् एव अस्तु धन्यवादः महोदय धन्यवादः हा अन्य कोऽपि अस्ति वा प्रायः समयः अभवत् महोदय अत्र भरत् one more question I have. हा वदतु महोदय अत्र अन्ये केऽपि न सन्ति वा कृपया अन्येभ्यः अपि अवसरं कल्पयन्तु हा वदतु everyone finishes Sabila. वदतु महोदय समापयतु भरत् महोदय ओके अत्र अब्रवीत् इति अस्ति किल हा अब्रवीत् कथं भवितुमर्हति मनुकाले we were not living at all. It is इत्युक्ते परोक्ष इति वक्तव्यमिति वा भवता अभिप्रायः परोक्ष लिट् no, I am saying lun lakar. Why not lun lakar? Because we should be saying avochat rather than महोदय अत्र पश्यतु इदानीम् एतादृशप्रश्नाः ममापि बहु भवति कुत्रचित् रामायणे एव इदानीं नमस्कृत्य इति शुद्धं वा नमस्कृत्वा इति शुद्धं वा इति प्रश्नः नमस्कृत्य खलु नमस्कृत्य तत्र तु उपसर्गः नास्ति अस्तु इदानीम् अत्र चलते वायुवेगेन पदमेकं न गच्छति चलति इति प्रसिद्धम् अस्ति परस्मैपदी किन्तु बहुत्र ग्रन्थेषु एवम् एतादृशं श्रूयते आत्मनेपदी तदा वयं किं वदामः एतद् आर्षप्रयोगः आर्ष इत्युक्ते ऋषिसम्बद्ध ऋषिभिः उक्तं तद् वयं किं गौरवेण स्वीकुर्मः इति तत्र वयम् इदमित्थं वक्तुं वयं के तावदेव तत्र अतः इदं शुद्धं न इति वक्तुम् अहं वा कः भवान् वा कः इति इत्येतावदेव एतद् ये कृतवन्तः एतद् आर्षप्रयोगः आर्ष इत्युक्ते ऋषिभिः प्रयुक्तः प्रयोगः इति सगौरवं स्वीक्रियते अतः एव इदानीं मूलसुभाषिता we will not change but in तात्पर्य etc we can मया अवगतं भवतः आशयः मया अवगतः एतद् तत्र उक्तम् आसीत् बहु प्राचीनकाले इति एतादृश बहूनि उदाहरणानि लभ्यन्ते महोदय पठनकाले तदर्थमेव अस्तु धन्यवादः इतोपि भगिनी कोऽपि एकः अस्ति चेत् कृपया नूतनानाम् अवसरं दद्मः अस्ति वा धीरज महोदय आं धन्यवादः मम प्रश्नम् अस्ति यत् स्वधर्म इति अर्थे किं लक्षणाः ते कश्चन लक्षणाः सन्ति न तत्तु पतञ्जलि योगसूत्रे यम नियम रूपेण अपि लिखितानि सन्ति यत् सत्यम् अस्तेयं शौचम् अस्तु तो न एतत् भवतः प्रश्नः वा एतत् किम् इति न अवगतं मया न प्रश्नः न इति मम कश्चित् ऑब्जर्वेशन् आसीत् यत् योगसूत्रमध्ये अपि ते यम नियम रूपेण सूचितवन्तौ अस्तु धन्यवादः अस्तु इನ್ನು 9 ಜನ ಇದ್ದಾರೆ ಮಹೋದಯ अतः भगिनी श्वः कृपया नूतनानां प्रथमम् अवसरं दद्मः अद्य पर्यन्तं ये प्रश्नं न कृतवन्तः तादृशाः भवति इदानीम् अहं वदामि तत् श्वः तादृशां कृते प्रथमम् अवसरं दत्वा समापयामः श्वः वयं मिलामः अद्यतनकक्षां समापयामः सर्वेभ्यः धन्यवादाः